श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। गोपालत्रिंशत् कविताजितकल्लोलिकन्याककान्तवक्षसे करुणादिगुणाढ्याय कमलानिधये नमः। लीलायष्टिमनोज्ञदक्षिणकरो बालार्कतुल्यप्रभः फालावेशितदिव्यरत्नतिलको मालावलीमण्डितः चेलावेष्टितमौलिमोहितजनचोलावनी मन्मथः वेलातीतदयारसार्धहृदयो मे लालितो मौलिना नन्दानन्दकबालकं निरुपमं वृन्दारकानां हितं मन्दानाममरद्विषां दितिभुवां सन्दारणे सादरं वृन्दारण्यविहारिणं नतिमतां सन्दायिनं सम्पदां कुन्दाकाररदाभिरामवदनं वन्दामहे सुन्दरं शोणाम्बोजलता मनोहरतमा गोनाग्रनृत्यन्मणिः वीणाहस्तमुनीन्द्रवर्णितगुणा कोनांशनाम्नो दृशः बाणां स्त्वय्यतनोः चिपत्यतितरां येनाङ्कुतुल्यानना प्राणास्ते परमाद्भुतं स्मरपितः शोणाब्जपत्रेक्षणा रक्ताम्बोजलताभिरामसविधं रक्तान्तरङ्गं ततः भक्तादीनमनोविलासविभवं मुक्ताविभूषोज्ज्वलं भक्तारं यशसा धनञ्जयरते युक्तात्मनां श्रीमतां मुक्तावद्यमहं भजामि सुभगं सक्तात्मचितं न ते सत्राजित्सहज प्रहारिहरिः यत्रा भवज्जाम्बवान् तत्रादीन्द्रगुहागृहे रणमहासत्रातिरं संविशन् कुत्रास्ते दिवसौर्यद्भिरिति यः पित्रादिभिश्चिन्तितः सुत्रामादिसुपर्वबृन्दविनुतस्य त्रायतां मामयात् नागाधीश्वरतुङ्गकोमलमहाभोगादिरूढो हरिः नागाधीश्वरकेदनादविवशो नागारिमारुह्यः यः आगाधाश्रितरक्षणप्रवणदीः वेगादतीवाकुलः रोगान्मांससमुद्वरन् भवमया भोगान् प्रददान्निजान् राधाकृष्णपदाम्बुजेस्तु सततं मेधा मदीया रता वेदा यद्ब्रह्म मातता न भगवान् द्वेधा ततो निर्गता आधारे जगतामनन्तमधुरे बोधामृतस्यन्दिनीः गाधा नाम गृणातु येन भवतो बाधाविहीना जनाः वेदानां शिरसां गणेषु विहरन् केदान्नतान् तारयन् मोदादानकदुन्दुभैरवतरन् श्रीधारयुक्तो भुवि भूधाराङ्गविभूषणं हरिमर्णमे दातृमैत्रे सितं पादाम्बोजमनाग्विलीन मनसः श्रीदादिदेवस्तुतः सेवानम्रसुरासुरेन्द्रमुकुटी भूवास पादाम्बुजं रेवा तात मनोहरात्मवदनं श्रीवासुदेवं भजे श्रीवाणीपतिमन्द ताविहितये श्रीवाजिवक्त्रायितं श्रीवार्धौ शयितं श्रितैकविवशं श्रीवारुणीपानुजं मीनाकारजुषा त्वया यदुपते नानागमान्वेषिणा मानातीतगुणौगररत्ननिधिना मानायकेन प्रभो वीणामोदविदायिना गतिविधौ दीनावनं कुर्वता गानावर्जितगोपि काकुलवता हे नाथ रक्षा वयं विद्यालालितपादपद्मभवता हद्याङ्कृतिं बेजुषा ह्यद्यालिङ्गितविग्रहेण सततं सद्याङ्ग संसेविना पद्यानां निवहे कवीश्वरकृते गद्यावलौ वा स्थितिं नद्या भानुभुवस्तटे कलयता मृदा ततिर्मैहसां गीता गोपपते त्वदब्जवद नोदीता सतां सन्ततिः प्रीता नाम यया विभाति नितरां दूता हिता सर्वदा सीता तत्र विलोकिता रिपुपुरे वाताङ्गजातेन या माता सैव समागतेति विदिता गीतापदेशादीति सोमाकारनिजास्य जातवचसा श्रीमानुजामोदकं कामारातिन ताङ्घ्रिपद्मयुगलं कामादिदोषापहं
सामाध्यैर्निगमैः सदा स्तुतपदं कामात्मजं तन्महं श्यामाम्बोदरकान्तिकान्तमनघं क्षेमाय मे जुम्बृते भूषाभूषितविग्रहेण कमला योषाधृतस्वरसा दोषानाथमुखेन भक्तजनता दोषानपाकुर्वता घोषानन्दकरेण चेष्टितगणे शेषानुजातात्मना भाषानाथनुतेन भातुघटिता सैषा मनीषा मम पारावारविशालशीतलपयः पुरावृते पत्तने माराकारविधाय वासमधुनां नीरावृतेऽस्मिन् पुरे मारारातिमुखाभिवन्दितहरे श्रीरायुधानन्तर श्रीराधामुखलोल पाहि विनतान् श्रीराजगोपालनः धीरोऽग्रेसरशौरिजात भगवन् कारागृहात् निर्गतः नीराढ्यां निशितां विलङ्घ्य सहसा सूरात्मजातां नदीं सारासारविवेकदूरवनिता जारादिराजो भवन् श्रीरामानुज हे कृपार संहार वारान्निधे पाहि माम् प्रेयान् भीष्मकजाम्बवत्तनुभवोः गेयानग श्रीनिधिः स्वीयान् पालयितुं सदा कृतमतिः माया कृताच्छादनात् मायाः श्रीदयैव दुष्टिविषयकायादवेनानतः पायान् मामगतः पयोजनयनः श्रीयादवानाम्बरः दारादारवराकारः दरादरः परः सुरादिपुरुषो रक्षन् सुरभि सुखदोऽस्तु नः आकुलं गोकुलं वृष्टा शैलेनापालयस्तयः व्याकुलं मे कुलं शौके बालकः पालय त्वयं नन्दस्य मन्दिरे पूर्वपार्थस्य स्यन्दनेन ततः नवनीतभुजे गीता नवनीतसृजे नमः नन्दस्य मन्दिरे गोभिः पार्थस्य स्यन्दने हयैः क्रीडतश्चरन्यासैः रनन्यासैश्च ते नमः काचित्ते सविदे विभाति सरसि भद्रा हरिद्राभिद्या युष्मत्सद्य समानमानमहिता सम्पूर्णनीरा सदा दृश्या भोगविमानमण्डपतनु प्राकारमध्यालया क्षीराम्बोनिधि भामिनीव भवतः सेवात्मभ्यागता हास्यं ते मधुरं विभातु हृदये श्रीराजगोप प्रभो लास्यं यत्र विशाल मुग्धवनिताभिस्वारिताक्षीक्षितं हास्यं तत्तदनेकभावविभवं भूयो विदत्ते शुभं रास्यं श्रीरसपूर्णता दृशमहातीते हरिद्वाह्ये क्षेत्रं चम्पककाननं कथमिदं यद्यम्पकानोकहाः भूयां संस्युरहो तदेव न परे रुचास्तु भूयस्थिताः तस्मादेवमहं करोमि हृदये देव सह साकृतिः श्रीमच्चम्पकनासिकस्तव वने मातर्हरिद्रे ततः गोपालार्णवमद्य सद्य वसति सोऽयं दिवा केवलं रात्रौ नाम सह प्रियाभिरनगस्त्वन्मध्य सद्यस्थितः गोपीभिः परिवेष्टितो विजयते श्रीराजगोपालकः तस्मादेव तवाभिदेति वितता मातर्हरिद्रेति नः रात्रौ किं नु सदैव देव तमणिस्त्वयेव गोपीकुलैः लिप्तैर्यत्सहरिद्रकुडकुमारसैः प्रीत्या समालिङ्गित काले सिक्ततनुश्च तैर्भवति यो भूयो हरिद्रारसैः तस्मात् तत्त्वविदो वदन्ति भवति मातर्हरिद्रेति नः भुजङ्गस्य निगूढस्य भुजङ्गस्य च कामदे विषाननः पुरोव्यक्तः परोव्यक्तो मृषाननः श्रातुं त्वत्सलिले मुहुर्मुहुरहो त्वत्तीरके मण्डपे कर्तुं चापजपादिकं तव तथा शोभां च संवीक्षितुं त्वत्तीरे वसतां सतां किल कुले दत्त्वा निजामात्मजां त्यक्त्वा चापपुरीं स चापवडुर्वूर्वासी बभौ मत्पिता मातुर्हरिद्रानदि माननीये श्रीराजगोपालविलासपूते श्रीराजगोपालपदाब्जसक्त स्वाम्यार्यमुख्यात् लव सेव्यति ते त्वदीयतीते पतितं निशायां घटेन सार्धं कलितापचारं श्रीरामवत्वं करुणां प्रदर्श्य मां काकवत् चाङ्गुलिहर्त्यरक्षः त्रिशपद्यमिदं स्तोत्रं कविश्रीनिधिना कृतं त्रिशं दलमिवाम्बोजं कलानिधि मुदुः पदम् इति गोपाल त्रिंशत् समाप्ता।